ॐ श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सीमाशनेश्वरी चिदग्निकुन्दसम्भूता दैवकार्यसमुद्यता ओद्यद्भानुसहस्रभा चतुर्बाहुसमन्विता रागस्वरूपपाशाद्या क्रोधाकारङ्कुचोज्ज्वला मानरूपेक्षुकोदण्ड पञ्चतन्मात्रसायका निजरुणाप्रभापुरमजद्ब्रह्माण्डमण्डल चम्पकशोकपुनगासुगन्धिकालसत्कच कुरुविन्दामणिश्रेणि कानात्कोटिरमण्डिता अष्टमी चन्द्रविभ्रज दालिकस्थलशोभिता मूकचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मारमङ्गलगृहतोरणशीलिका वक्त्रलक्ष्मीपरिवह चालन्मीनभसोलोचना नवशम्पकपुष्पाभनाशदन्ताविराजिता ताम्रकान्तितिरस्कारी नासाभरन्नभासुरा कादम्बमञ्जरीक्लुप्ता कर्णापुरमनोहर तातङ्कयुगलीभूता तापनोदुत्पमण्डल पद्मरागशिलादर्श परिभाविकपोलभुः नवविद्रुमबिम्बश्रीन्याकरिरदनच्छदा शुद्धविद्यङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरावितकामोदसमाकर्षदिगन्तर निजसलापमाधुर्य विनिर्वर्चितका चपि मन्दस्मिताप्रभापुरमजत्कामेशमानसा आनकलितसदृश्याचुबुकश्रीविराजिता कामेशबद्धमङ्गल्यसूत्रशोभितकन्धर कनकङ्गदकीयूरकमनीयभुजन्विता रत्नग्रैवैयचिन्तकलोलमुक्तफलान्विता कामेश्वरा प्रेमारत्नमणिप्रतिपनास्तनी नाभ्यालवलरोमालिलता फलकुचद्वयी लक्ष्यरुमालताधारता सामुन्नेयमध्यमा स्तनभरदलं मद्यपतबन्धावलित्रयम् अरुणरुणकौसुम्ब वस्त्रभस्वकथितति रत्नकिङ्किणिकारम्या रसनधमभूषिता कामेशज्ञानज्ञात सौभाग्यमर्दावोरुद्वयन्विता माणिक्यमुकुटाकार जानुद्वयविराजिता इन्द्रगोपपरिक्षिप्ता स्मारतुनभङ्गिका गुद्धा गुल्फकुर्मपृष्ठा जायिष्णुप्रपदन्विता नाकादिति संचान नामजनतमोगुणा पदद्वयं प्रभाजलपराकृतसरोरुह चिञ्जनमणिमञ्जीरमण्डितश्रीपदम्बुजा मरलिमन्दगमनमहालयन्वय। शिवादिः सर्वरुणनवाद्यङ्गी सर्वाभरणभूषिता शिवकामेश्वरं काष्ठा शिव स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमानगरनायिका चिन्तामणिगृहन्तस्था पञ्चब्रह्मासनस्थिता महापद्मतविसंस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवऋषिगणसङ्गतस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता सम्पत्करी समारूढा सिन्धुव्रजसेविता अश्वारूढाधिष्ठितस्वा कोटिकोटिभिरावृता चक्रराजरथारूढा सर्वायुधा परिष्कृता गेयचक्ररथारूढा मन्त्रिणी परिसेविता गिरिचक्ररथारूढा दण्डनाथा पुरस्कृता ज्वालामालिनीक्षिप्ता वाणीप्रकारवाद्यगा बन्धसैन्यावधोद्युक्ता शक्तिविक्रमहर्षिता नित्यपराक्रमातुपनिरीक्षणसमुत्सुका बन्धपुत्रवधोद्युक्ता बलविक्रमनन्दिता मन्त्र्यम्बा विरचिता विसङ्गबद्धतोषिता विशुग्रप्राणहरणा वाराही वीर्यनन्दिता कामेश्वरमुखालोका कल्पिता श्रीगणेश्वर महागणेशनिर्विघ्ना विघ्नयन्त्रप्रहर्षिता बन्धसुरेन्द्रनिर्मुक्ता शस्त्रप्रत्यस्त्रवर्षिणी करङ्गुलीनखोत्पन्ना नारायणदशाकृतिः महापाशुपतास्त्राणि निर्दग्धासुरसैनिका कामेश्वरस्त्रनिर्दग्धबन्धासुरसैन्यका ब्रह्मोपेन्द्रमहेन्द्रादि देवसंस्तुतवैभव हरनिद्राग्निसन्दग्धा कामसञ्जीवनौषधिः। श्रीमद्भगवद्गीतैकस्वरूपमुखपङ्कजा कण्ठाद्धकटिपर्यन्ता मध्यकुटस्वरूपिणी शक्तिकुटैकतापना कात्यादुपगधारिणी मूलमन्त्रात्मिका मूलकूटत्रयकलैवरा कोलमृतैकराशिका कुलसङ्कैतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुलसमयन्तस्था समायाचारतत्परा मूलाधारैकनीलाया ब्रह्मग्रन्थिविभेदिनी मणिपुरान्तरोदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्रारं भुजारूढा सुदशरविवर्जिनी तदिलता समारोचिः षट्चारोपरिसंस्थिता महाशक्तिकुण्डलिनी विषतन्तुतनीयसी भवानी भवनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्ति भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगाम्या भक्तिवस्याभयापहा। शाम्भवी शरदाराध्या शर्वाणी शर्मदायिनी। शङ्करी श्रीकरी साध्वी शरचन्द्रनिभानना। शतोदरी शन्तिमती निराधारा निरञ्जना। निर्लिपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निश्चला शान्ता निष्कामा निरुपालवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्या शुद्धा नित्या बुद्धा निरवद्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपधिर्निरीश्वरा। निरागरागमाथानि निर्मदामदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहमोहनाशिनी। निर्मनामनतहन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमानी निर्लोभा लोभनाशिनी। निसंभया संभयाग्नि निर्भावा भावनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नाशा मृत्युमातानि निष्क्रिया निष्परिग्रहा। निस्तूला नीलाचिकुरा निरापाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दोष्टा दुरा दुराचारा शमानि दोषवर्जिता। सर्वज्ञा सन्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमाही सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोमयी मणि। माहेश्वरी महादेवी महालक्ष्मी मृदाप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासद्वा महाशक्तिर्महारतिः। महाभोगा महैश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्र महामन्त्र महायन्त्र महासना। महायागा क्रमाराध्या महाभैरवपूजिता। महेश्वरा महाकल्पा महातन्दावसाक्षिणी। महाकामेश माहिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्युपचाराद्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटियोगिनिगणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। शरुरूपा शरुहसा शरुचन्द्रकलाधरा। चराचरा जगन्माता शक्रराजानिकेतना। पार्वती पद्मनयना पद्मरागा समप्रभा। पञ्चप्रैतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा जिज्ञानागणरूपिणी। ध्यानध्यतृदयरूपा धर्मधर्मविवर्जिता। विश्वरूपा जगरिणी स्वपन्ती तैजसात्मिका। सुप्तप्रज्ञात्मिका तुर्या सर्वावस्थाविवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहरिणी रुद्ररूपा तिरोधानकरेश्वरी। सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसहोदरी उन्मेषा निमिषोत्पन्ना विपन्ना भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् अभ्रमाकितजननी वर्णाश्रमविदायिनी निजज्ञारूपनिगमपुण्यपुण्यफलप्रदा श्रुतिश्रीमन्तसिन्दूरीकृतपदाब्जतूलिका सकलागमसन्दोह सूक्तिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णभोगिनी भुवनेश्वरी अम्बिकानदिनिदान हरिमा ब्रह्मेन्द्रसेविता नारायणी नदारूपा नामरूपविवर्जिता ह्रीं करी ह्रीमतिरुद्य ययो हेयोपादेयवर्जिता राजराजार्चिता राज्ञी राम्या राजीवलोचना रञ्जनी रमणीरास्य राणा किङ्किणिमेखला रामराकेन्दुवदना रातिरूपरतिप्रिया रक्षाकरी रक्षासग्नि रामा रामानलम्पता काम्या कामाकलारूपा कदम्बकुसुमप्रिया काल्याणी जगति कन्दा करुणासरसागर कालवती कलालापा कान्ता कदम्बरी प्रिया वरदा वमनायना वरुणि मदवीश्वर विश्वरिका वेदा वेद्या विन्ध्या चालानिवासिनी विधात्री वैदजानानि विष्णुमयविलासिनी क्षेत्रस्वरूपक्षेत्रेशी क्षेत्रक्षेत्रज्ञापालिनी क्षयवृद्धिनिर्मुक्ता क्षैत्रपाला समर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वरिणी वामाकेशी वाणी मन्दालवासिनी मतिमत्कल्पलातिका पशुपशाविमोषिणी संहृता शैषपञ्चादा सदाचारप्रवर्तिका तापत्रयाणि संताप्ता समाह्लादनचन्द्रिका तारुणी तपसराध्या तनुमजातमोपहा क्षितिस्तत्पदलक्ष्यार्था चिदैकरसरूपिणी स्वस्पन्दनलविभूता ब्रह्माद्यानन्दसन्ततिः परप्रत्यक्षितिरूपा प्रशान्ति परदैवता माध्यमा वैखरीरूपा भक्ता मानसहंसिका कामेश्वर प्राणानन्दी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जलन्धरस्थिता ओद्यनपीतनीलाया बिन्दुमण्डलवासिनी राहोयागक्रमारन्ध्या राहस्तर्पणतर्पिता साध्या प्रसादिनी विश्वासाक्षिणी साक्षिवर्जिता षडङ्गदैवतायुक्ता षड्गुण्यपरिपूरिता नित्या क्लीना निरूपमा निर्वाणसुखदायिनी नित्यशोदाशिकारूपा श्रीकान्तार्धशरीरिणी प्रभवती प्रभारूपा प्रदिजा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधकारा विद्या विद्यास्वरूपिणी। महाकामेशनयना कुमुदाह्लादकौमुदी। भक्तहर्दा तमोभेदा भानुमद्भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टैष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचमगोचरा।